ओम श्री गणेशाय नमः। अथ श्री लक्ष्मी नारायण स्तोत्रम्। सत्यव्रत क्षेत्र ललाम भूतो बाहासरितीर विराजमानः मखी प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्या आत्रेय गोत्राम्बुधिपूर्णचन्द्रः आचारशीलै रभितो वरिष्ठः आशास्यमानः परभक्तियुक्तः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सतसम्प्रदाया वनबद्धदीक्षः त्वया प्रदाता जगतां विभान्तिं भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्तीम् अस्तोकदिव्या ध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरिकृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेय गोत्रे कजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकः अत्र्यन्वयायान्वयविद्वदग्र्यः सुस्वद्वरेर्ध्वरवेदिप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्रीश्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वां यमपयं प्रावयते स्म हृष्टो वरप्रदो वारणशैलमूर्ध्निं देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वा नपराधवर्गान् हृद्ये समीक्ष्य स्वसुधाकटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः
श्रीवेङ्कटाचार्यमुखः कवीन्द्रः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धाम निवर्धमानो दब्रं परम धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्भवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनाम धृत्या वसेम नारायण ते कटाक्षे श्रीसूक्त होमेन कृतेन भक्त्या ग्राम समृद्धिं सकलामुपैतु देव समारा धन संप्रहृष्टः अभीष्टदायी सततं विभातु अत्रन्ववाये जनिमेत्य सेवा रतेन मावा सरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतन निर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरितीरविराजमानः मखी प्रकृष्टो यर्षाणिपालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रः आचारशीलै रभितो वरिष्ठः आशास्यमानः परभक्तियुक्तः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगते प्रसिद्धः सतसम्प्रदाया वनबद्धदीक्षः त्वया प्रदाता जगतां विभान्तिं भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरिकृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे कजनी प्रकृष्टः द्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था
ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकः अत्र्यन्वयायान्वयविद्वदग्रः सुस्वद्वरेरध्वरवेदिप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्रीश्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वां यमपयं प्रावयते स्म हृष्टो वरप्रदो वारणशैलमूर्ध्निं देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वा नपराधवर्गान् हृद्ये समीक्ष स्वसुधाकटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धाम निवर्धमानो दब्रं परम धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्भवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्रन्ववाये जनिमेत्य सेवा रतेन मावा सरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरितीरविराजमानः मखी प्रकृष्टो यर्षाणिपालै
नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रः आचारशीलै रभितो वरिष्ठः आशास्यमानः परभक्तियुक्तः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सतसम्प्रदाया वनबद्धदीक्षः त्वया प्रदाता जगतां विभान्तिं भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्तिम् अस्तोकदिव्याध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे कजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकः अत्र्यन्वयायान्वयविद्वदग्र्यः सुस्वद्वरेरध्वरवेदिप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्रीश्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वां यमपयं प्रावयते स्म हृष्टो वरप्रदो वारणशैलमूर्ध्निं देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वा नपराधवर्गान् हृद्ये समीक्ष्य स्वसुधाकटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धाम निवर्धमानो दब्रं परम धाम समाश्रितोऽसि
अधभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायणसंविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्भवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्रन्ववाये जनिमेत्य सेवा रतेन मावा सरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरितीरविराजमानः मखी प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रः आचारशीलै रभितो वरिष्ठः आशास्यमानः परभक्तियुक्तः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगते प्रसिद्धः सतसम्प्रदाया वनबद्धदीक्षः त्वया प्रदाता जगतां विभान्तिं भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरिकृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे कजनी प्रकृष्टः द्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः
किलयायजो कहे अत्र्यन्वयान्वयविद्वदग्रे सुस्वद्वरेर ध्वरवेदिदि प्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसेः किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वां यमपयं प्रावयते स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वा नपराधवर्गान् हृद्ये समीक्ष स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धाम निवर्धमानो दब्रं परम धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्भवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनाम धृत्या वसेम नारायण ते कटाक्षे श्रीसूक्त होमेन कृतेन भक्त्या ग्राम समृद्धिं सकलामुपैतु देव समारा धन संप्रहृष्टः अभीष्टदायी सततं विभातु अत्रन्ववाये जनिमेत्य सेवा रतेन मावा सरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरितीरविराजमानः मखी प्रकृष्टो यर्षाणिपालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्रां बुधिपूर्णचन्द्रः
आचारशीले रभितो वरिष्ठः आशास्यमानः परभक्तियुक्तः नारायणो भाति सहैव लक्ष्म्यां श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सतसम्प्रदाया वनबद्धदीक्षः त्वया प्रदाता जगतां विभान्तिं भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्तिम् अस्तोकदिव्याध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरिकृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे कजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकः अत्र्यन्वयायान्वयविद्वदग्र्यः सुस्वद्वरेरध्वरवेदिप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्रीश्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वां यमपयं प्रावयते स्म हृष्टो वरप्रदो वारणशैलमूर्ध्निं देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वा नपराधवर्गान् हृद्ये समीक्ष्य स्वसुधाकटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धाम निवर्धमानो दब्रं परम धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः
विधि प्रणीते सुभगेष्वमेधे समुद्भवन श्यामलः व्यवाह अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्रन्ववाये जनिमेत्य सेवा रतेन मावा सरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरितीरविराजमानः मखी प्रकृष्टो यर्षाणिपालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रः आचारशीलै रभितो वरिष्ठः आशास्यमानः परभक्तियुक्तः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सतसम्प्रदाया वनबद्धदीक्षः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि अत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे कजनी प्रकृष्टः द्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकः अत्र्यन्वयान्वयविद्वदग्र्यः सुस्वद्वरेरध्वरवेदिदीप्रेः श्रीवादिहंसाम्बुदसूरिवर्य
वंशावतंसेः किल विप्रवर्येः श्री श्रीनिवासा त्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वां यमपयं प्रावयते स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वा नपराधवर्गान् हृद्ये समीक्ष स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धाम निवर्धमानो दब्रं परम धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्भवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षेः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवः समाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्रन्ववाये जनिमेत्य सेवा रतेन मावा सरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरितीरविराजमानः मखी प्रकृष्टो यर्षाणिपालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रः आचारशीलै रभितो वरिष्ठः आशास्यमानः परभक्तियुक्तः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या
जगते प्रसिद्धः सतसम्प्रदाया वनबद्धदीक्षः त्वया प्रदाता जगतां विभान्तिं भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्तिम् अस्तोकदिव्याध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरिकृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे कजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकः अत्र्यन्वयायान्वयविद्वदग्र्यः सुस्वद्वरेरध्वरवेदिति प्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्रीश्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वां यमपयं प्रावयते स्म हृष्टो वरप्रदो वारणशैलमूर्ध्निं देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वा नपराधवर्गान् हृद्ये समीक्ष्य स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धाम निवर्धमानो दब्रं परम धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्भवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः
कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षे श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतु देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातु अत्रन्ववाये जनिमेत्य सेवा रतेन मावा सरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यर्षाणिपालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रः आचारशीलै रभितो वरिष्ठः आशास्यमानः परभक्तियुक्तः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रे सरमाननीयः आचार्यवर्या जगति प्रसिद्धः सतसम्प्रदाया वनबद्धदीक्षः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि अत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे कजनी प्रकृष्टः द्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायण त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकः अत्र्यन्वयान्वयविद्वदग्र्यः सुस्वद्वरैर्ध्वरवेदिदीप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्रीश्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं
प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वां यमपयं प्रावयते स्म हृष्टो वरप्रदो वारणशैलमूर्ध्निं देवाधिराजो पयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययोपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वा नपराधवर्गान् हृद्ये समीक्ष्य स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छा यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धाम निवर्धमानो दब्रं परम धाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्भवन श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्राम धृत्या वसेम नारायण ते कटाक्षे श्रीसूक्त होमेन कृतेन भक्त्या ग्राम समृद्धिं सकलामुपैतु देव समारा धन संप्रहृष्टः अभीष्टदायी सततं विभातु अत्रन्ववाये जनिमेत्य सेवा रतेन मावा सरघूत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि।